ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಇವತ್ತು ಮಾಘ ಅಮಾವಾಸ್ಯೆ ಇವತ್ತಿನಿಂದ ಮಾಸ ಶುರುವಾಗುತ್ತದೆ ಹಾಗಾಗಿ ಈ ಅಮಾವಾಸ್ಯೆಯನ್ನು ಮಾಘ ಅಮಾವಾಸ್ಯೆ ಎಂದು ಕರೆಯುತ್ತಾರೆ ಈ ಅಮಾವಾಸ್ಯೆ ತುಂಬಾ ಶಕ್ತಿಶಾಲಿಯಾದದ್ದು ಮತ್ತು ಇವತ್ತು ಕೇಳಿದ ಮಂತ್ರಗಳು ಸಾವಿರ ಪಟ್ಟು ಹೆಚ್ಚು ಫಲವನ್ನು ಕೊಡುತ್ತವೆ ಇಂದು ನಾವು ಶ್ರೀರಾಮದೇವರೇ ಬರೆದ ಅಹೋಬಿಲ ನರಸಿಂಹ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ಕೇಳಿದರೆ ಸಹಸ್ರಪಟ್ಟು ಹೆಚ್ಚು ಫಲ ಸಿಗುತ್ತದೆ ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ರಕ್ಷಣೆ ಸಿಗುತ್ತದೆ ಸಕಲ ಪಾಪನಾಶವಾಗುತ್ತದೆ ಹಾಗೂ ಶತ್ರು ನಾಶವಾಗುತ್ತದೆ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಈ ಶ್ಲೋಕದಲ್ಲಿ ನಿಷ್ಪಾಪಿ ಅಂದರೆ ಪಾಪ ಮಾಡದೇ ಇರುವ ವ್ಯಕ್ತಿ ಯಾರು ಎಂದು ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಹೇಳುತ್ತಿದ್ದಾರೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ ಯುಂಜನ್ನೇವ ಸದಾತ್ಮನ ಯೋಗಿ ವಿಗತ ಸುಖೇನ ಬ್ರಹ್ಮ ಸಂಸ್ಪರ್ಶಂ ಅತ್ಯಂತ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಹೀಗೆ ಯಾವಾಗಲೂ ಯೋಗಾಭ್ಯಾಸ ಮಾಡುವಂತ ಯೋಗಿಯು ನಿಷ್ಪಾಪನಾಗಿ ಬ್ರಹ್ಮಾನುಭವದ ನಿರತಿಶಯಾನಂದವನ್ನು ಸುಖವಾಗಿ ಹೊಂದುತ್ತಾನೆ ಎಂದು ಮಂತ್ರ ಜಪಿಸುವ ಮೊದಲು ನನ್ನದೊಂದು ವಿನಂತಿ ಭಕ್ತರೆ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಓಂ ನರಸಿಂಹಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ीडियो लैक् भुच्चि मन्त्र के अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् श्रीनृसिंहं अस्थौ शी कमलापतिं अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तो शीत्कमलापतिम् अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रिनृसिंहम् कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रिनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहोबिलम् बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तुकमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तुकमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रिनृसिंहम् अस्ौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तुकमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रिनृसिंहम् अस्तु कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रिनृसिंहम् अस्ौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहोबिलम् बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रिनृसिंहम् अस्तु कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रिनृसिंहम् अस्ौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तुकमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रिनृसिंहम् अस्तु कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रिनृसिंहम् अस्ौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलं नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रिनृसिंहम् अस्तुकमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रिनृसिंहम् अस्तु शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम् अहो बिलम् नारसिंहम् गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्थौ शीत्कमलापतिम्